श्रीमद्भागवतं चतुर्थस्कन्धः अद द्वादशोऽध्यायः 22 श्लोकम्। तं कृष्णपादाभिनिविष्टचेतसं दत्ताञ्जलिं प्रसयनम्रगन्धरं सुनन्दनन्दवनन्दवूपस्पृश्य सस्मितं प्रत्यूचतु पुष्करनाभसम्मतौ सुनन्दनन्दपूचतु गोपो राजन्न सुभद्रं ते वाचं नो भयतः शृणु यः पञ्चवर्षस्तपसा भवान् देवमतिदृपत् तस्याखिल जगत्तादुरावां देवस्य सार्गिलः भाषताविगसम्प्राप्तौ नेतुं त्वां भगवत्पदं सुदुर्जयं विष्णुपदं चितं त्वया यत्सूरयो भ्राव्य विचक्षते परम् आतिष्ठतं तच्चन्द्रदीवागरादयो ग्रहक्षदारा परियन्ति दक्षिणम् अनास्तितं ते पितृभिरन्यैरभ्यङ्गगद्गिचित् आदिष्टजगतां वन्द्यं तद्विष्णो परमं पदम् एतत् विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्यम् अन्नदीरूढं त्वमर्कषि मैत्रेयोवाच निशम्य वैकुण्ठनिजयोगमुख्ययोर्मधुच्युतं वाचमुरुक्रमप्रियः कृताभिषेक कृतनित्यमङ्गलो मुनीन् प्रणम्य शिशम् अभ्यवादयत् परित्याप्यक्षदिष्ण्याग्रयं पाशतम् अभिवन्द्य च येष तद्दिष्टातुं बिभ्रद्रूपं हिरण्मयम् उत्तानपतपुत्रो तदशान्तकमागतं मृत्योर्मूर्ध्नि पदं दत्त्वा आरुरोहाद्भुतं गृहं तथा दुन्दुभयो नेतुको मृदङ्गपनवादयः गन्धर्वमुख्या प्रजुगुको वेदो कुसुमवृष्टयः स च स्वर्लोकमारोक्ष्यन् सुनीतिं जननीं ध्रुवः अन्वस्मरगतं हित्वा दीनां याशेतृविष्टपम् यदि व्यवसितं तस्य व्यवसाय शुरोत्तमौ दर्शयामाश दुर्देवीं पुरोयानेन गच्छतिं तत्र प्रशंसद्भिः पतिवैमानिकैशुरैः अवकीयमानो ततृषे कुसुमैक्रमशो ग्रहाण त्रिलोक्यं देवयानेन सोऽधिव्रज्य मुनीनपि परस्ताप्यत्रिवगतिः विष्णोर्पदम् अदाप्यकात् यत्प्रजा प्राजमानं स्वरुचैव सर्वतो लोकाश्रयो ह्यनु विभ्राजन्तयेते यन्नाव्रजन्तुषो यो नानुग्रहो व्रजन्ति पत्राणि चरन्ति ये निशं शान्ता समत्रिषक शुद्धा सर्वभूता नुरञ्जनाः यात्यञ्च शाद्युतपदम् अच्युत प्रियबान्धवाः इति उत्तानपदः पुत्रो ध्रुव कृष्णपरायणः अभूतत्रयाणां लोकानां शूडामणिरिवामलः गम्भीरवेको निमिषं ज्योतिषां चक्रमाहितं यस्मिन् प्रमति कौरव्य मेत्यामिव गवां कनक महिमानं विलोक्यास्य नारदो भगवान् ऋषिः आदोत्यं विदुदन् लोकान् शत्रे घायात् प्रचेदसां नारदोवाच नूनं शृणीते पदिदेवतायास्तमप्रभावस्य सुतस्य तां गतिं दृष्ट्वा पे उपायानपि वेदवादिनो नैवादिगन्तुं प्रभवन्ति किं नृपाः यः पञ्चवर्षो गुरुधारवाक्सरैः भिन्नेतयादो कृतयेन दूयता वनं मदादेशकरोजितं प्रभुं जिकाय तद्भक्तगुणै पराजितं यक्षन्द्रबन्धुः पिवितस्यादिरूढ मन्वारुरुक्षेदपि वर्षभूकैः षट्पञ्चवर्षो यदहोभिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदं मैत्रेयोवाच एतत्ते विहितं सर्वं यत्पृष्टोकमिकद्वया ध्रुवस्योतामयस्स चरितं सम्मतं सतां धन्यं यशस्यमायुष्यं पुण्यं सस्तयनं मगत् स्वर्ग्यं द्रव्यं सौमनस्यं प्रश्य मगमर्शनम्।